हे रम्भोपनिषत् ॐ सहनावतु सहनभुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः शान्ति अथातो हे रम्भोपनिषदम् व्याख्यास्यामः गौरी सा सर्वमङ्गला सर्वज्ञम् परिसमेत्योवाच अधीः भगवन्नात्मविद्याम् प्रशस्ताम् यया जन्तुर्मुच्यते मायया च यतो दुःखाद्विमुक्तो याति लोकं परं शुभ्रं केवलं सात्विकञ्च तां वैसहो वाचा महानुकम्पा सिन्धुर्बन्धुर्भुवनस्य गुप्ता श्रद्धस्वैतगौरी सर्वात्मना त्वं मा ते भूयः संशयोऽस्मिन् कदाचित् हेरम्बतत्त्वे नो वै योगान् नैव तपोबलेन नैवायुधप्रभावतो पुरा त्रिपुरं दैवयोगात् तस्यापि हेरम्बगुरो प्रसादाव्यथा विरिञ्चिर्गरुडो मुकुन्दः देवस्य यस्यैव बलेन भूयः स्वं स्वं हितं प्राप्य सुखेन सर्वम् मोदन्ते स्वे स्वे पदे पुण्यलब्धे सर्वैर्देवैर्पूजनीयो गणेशः प्रभुप्रभूणामपि विघ्नराजः सिन्धूरवर्णः पुरुषः पुराणः लक्ष्मीसहायोकुराकृतिश्चतुर्भुजश्चन्द्रकलाकलापः मायाशरीरो मधुरस्वभावस्तस्य ध्यानात् पूजनात् तत्स्वभावः संसारपारं मुनयोपि यान्ति स वा ब्रह्मा सप् प्रजेशो हरिः सह इन्द्रः सच्चन्द्रः परमः परमात्मस एव सर्वो भुवनस्य साक्षी स सर्वलोकस्य शुभाशुभस्य तं वै ज्ञात्वा मृत्युम् जन्तुः नाम्न्यः पन्था दुःखविमुक् ते हेतु तुहुं भूतेषु शुभों ते शुगनेशा मेकम् विज्ञायतम् रत्युमुखात् प्रमुच्छते साये वमास्थाया शरीरा मेकम् मायामयं मोहयती सर्वं सप्रत्यहं कुरुते कर्मकाले साये वकर्मणि करोति देवो हे को गणेशो बहुधानि विष्टः सपूजितः सन्सन्मुखोऽभिभूत्वा दन्तिमुखोऽष्ठमनन्तशक्तिः स वै सवैबलं बलिनामग्रगण्यः पुण्यः शरण्यः सकलस्य जन्तो तमेकदन्तं गजवक्त्रमीशं विज्ञाय दुःखान्तमुपैति सद्य लम्बोदरोऽहम् पुरुषो तमोहं विघ्नान्तकोऽहं विजयात्मकोऽहम् नागाननोहं न ना मतां सुसिद्धः स्कन्धाग्रगण्यो निखिलोऽहमस्मि न मेन्तरायो न च न पुण्यपापे मम तन्मयस्य एवं विदित्वा गणनाथतत्त्वम् निरन्तरायम् निजबोधबीजम् क्षेमकरम् सन्ततसौख्यहेतुम् प्रयान्ति शुद्धम् गणनाथतत्त्वम् विद्यामिमाम् प्राप्य गौरी महेशादभीष्टसिद्धिम् समवापसद्य पूज्या परासाच जजाप मंत्रम शंभुं पतिं प्राप्य मुदम हयाप य इमां हेरं भोपनिषदमधीते स सर्वां कामान लभते स सर्वपापैः मुक्तो भवति स सर्वैर्वेदैज्ञार्तो भवति स सर्वैर्देव्यै पूजितो भवति स सर्ववेदपारायणफलम् लभते स गणेशसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनो भुनक्तु सह करवावहै तेजस्वीनावधीतमस्तमा विषावें ओ ओ शाति शांति शाँ